अथैकोनपञ्चाशः सर्गः। सीताया वचनम् श्रुत्वा दशग्रीवः प्रतापवान् हस्ते हस्तम् समाहत्य चकार सुमहद्वपुः। समैथिलीम् पुनर्वाक्यम् बभाषे वाक्यकोविदः। नोन्मत्तया श्रुतौ मन्ये मम वीर्यपराक्रमौ। उद्वहेयम् भुजाभ्याम् तु मेदिनीमम्बरे स्थितः। आपिबेयम् समुद्रम् च मृत्युम् हन्याम् रणे स्थितः। अर्कम् तुद्याम् शरैस्तीक्ष्णैर्विभिन्द्याम् हि महीतलम्। कामरूपेण उन्मत्ते पश्य माम् कामरूपिणम्। एवमुक्तवतस्तस्य रावणस्य शिखिप्रभे। क्रुद्धस्य हरिपर्यन्ते रक्ते नेत्रे बभूवतुः। सद्यः सौम्यम् परित्यज्य तीक्ष्णरूपम् स रावणः। स्वम् रूपम् कालरूपाभम् भेजे वैश्रवणानुजः। संरक्तनयनः श्रीमान् स्तप्तकाञ्चनभूषणः। क्रोधेन महताविष्टो नीलजीमूतसन्निभः। दशास्यो विंशतिभुजो बभूव क्षणदाचरः। सपरिव्राजगच्छद्महाकायो विहाय तत्। प्रतिपेदे स्वकम् रूपम् रावणो राक्षसाधिपः। रक्ताम्बरधरस्तस्थौ स्त्रीरत्नम् प्रेक्ष्य मैथिलीम्। सतामसितकेशान्ताम् भास्करस्य प्रभामिव। रसनाभरणोपेताम् मैथिलीम् रावणोऽब्रवीत्। त्रिषु लोकेषु विख्यातम् यदि भर्तारमिच्छसि। मामाश्रयवरारोहे तवाहम् सदृशः पतिः। माम् भजस्व चिराय त्वमहम् श्लाघ्यः पतिस्तव। नैव चाहम् क्वचिद्भद्रे करिष्ये तव विप्रियम्। त्यज्यताम् मानुषो भावो मयि भावः प्रणीयताम्। राज्याच्युतमसिद्धार्थम् रामम् परिमितायुषम्। कैर्गुणैरनुरक्तासि मूढे पण्डितमानिनी। यस्त्रियो वचनाद्राज्यम् विहाय स सुहृज्जनम्। अस्मिन् व्यालालुचरिते वने वसति दुर्मतिः। इत्युक्त्वा मैथिलीम् वाक्यम् प्रियार्हाम् प्रियवादिनीम्। अभिगम्य सुदुष्टात्मा राक्षसः काममोहितः। जग्राह रावणः सीताम् बुधखे रोहिणीमिव। वामेन सीताम् पद्माक्षीम् मूर्धजेषु करेण सह। ऊर्वोऽस्तु दक्षिणेनैव परिजग्राह पाणिना। तम् दृष्ट्वा गिरिशृङ्गाभम् तीक्ष्णदंष्ट्रम् महाभुजम्। प्राद्रवन्मृत्युसङ्काशम् भयार्तावनदेवताः। स च मायामयो दिव्यः खरयुक्तः खरस्वनः। प्रत्यदृश्यत हेमाङ्गो रावणस्य महारथः। ततस्ताम् वरुषैर्वाक्यैरभितर्ज्य महास्वनः। अङ्केनादाय वैदेहीम् रथमारोपयत्तदा। सा गृहीतातिचुक्रोश रावणेन यशस्विनी। रामेति सीता दुःखार्ता रामम् दूरम् गतम् वने। तामकामाम् सकामार्तः पन्नगेन्द्रवधूमिव। विचेष्टमानामादाय उत्पपाताथ रावणः। ततः सा राक्षसेन्द्रेण ह्रियमाणा विहाय सा। भृशम् जक्रोशमत्तेव भ्रान्तचित्ता यथातुरा। हा लक्ष्मण महाबाहो गुरुचित्तप्रसादका। ह्रियमाणाम् न जानीषे रक्षसा कामरूपिणा। जीवितम् सुखमर्थम् च धर्महेतोः परित्यजन्। ह्रियमाणामधर्मेण माम् राघव न पश्यसि। ननु नामा विनीतानाम् विनेतासि परन्तप। कथमेवम् विधम् पापम् न त्वम् शाधिः रावणम्। न तु सद्यो विनीतस्य दृश्यते कर्मणः फलम्। कालोऽप्यङ्गीभवत्यत्र सस्यानामिव पक्तये। त्वम् कर्म कृतवानेतत्कालोपहत चेतनः। जीवितान्तकरम् घोरम् रामाद्व्यसनमाप्नुहि। हन्तेदानीम् स कामातु कैकेयी बान्धवैः सह।
ह्रियेयम् धर्मकामस्य धर्मपत्नी यशस्विनः आमन्त्रये जनस्थाने कर्णिकारांश्च पुष्पितान् क्षिप्रम् रामाय शंसध्वम् सीताम् हरति रावणः हंससारथसङ्घुष्टाम् वन्दे गोदावरीम् नदीम् क्षिप्रम् रामाय शंसत्वम् सीताम् हरति रावणः दैवतानि च यान्यस्मिन् वने विविधपादपे नमस्करोम्यहम् तेभ्यो भर्तुः शंसतमाम् हृताम् यानि कानिचिदप्यत्र सत्त्वानि विविधानि च सर्वाणि शरणम् यामि मृगपक्षिगणानि वै ह्रियमाणाम् प्रियाम् भर्तुः प्राणेभ्योऽपि गरीयसी विवशाते हृता सीता रावणेनेति शंसता विदित्वा तु महाबाहुरमुत्रापि महाबलः आनेष्यति पराक्रम्य वैवः स्वतहृतामपि सा तदा करुणावाचो विलपन्ती सुदुःखिता वनस्पतिगतम् गृध्यम् ददर्शायतलोचना सा तमुद्वीक्ष्य शुश्रोणी रावणस्य वशम् गता समाक्रन्दद्भयपरा दुःखोपहतया गिरा जटायो पश्यमामार्य ह्रियमाणामनाथवत् अनेन राक्षसेन्द्रेण करुणम् पापकर्मणा नैष वारयितुम् शक्यस्त्वया क्रूरो निशाचरः सत्त्ववाञ्छितकाशी च सायुधश्चैव दुर्मतिः रामाय तु यथा तत्त्वम् जटायो हरणम् मम लक्ष्मणाय च तत्सर्वमाख्यातव्यमशेषतः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 49 सर्गः।